ॐ हिरण्यवर्णां हरिणीं सुवर्णरजसास्रजां चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो मावाह त्वां मावाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामाश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपाह्मये श्रीर्मा देवी जुसतां कांसोऽस्मितां हिरण्यप्राकारामार्धं ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां त्वां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायस्य बाह्यलक्ष्मीः उपैतु मां देवसखकीर्तिं च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामालं ज्येष्ठमलक्ष्मि नाशय मह्यम्। अभूतिमसमृद्धिं च सर्वां निर्लुद मे गृहे गन्धद्वारां दुराधर्षां नित्यपुष्टां कर्षिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं मनस्तकाममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्री श्रेयान्त यशकर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपत्सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे नीचदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो मावाह आर्द्रां यत्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदो मावाह त्वां मावाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यां प्रभूतां गावो दास्यास्वन् विन्देयं పురుషానహం. ఇది మాంగళ్య గౌరీ పూజ. శ్రీమాత్రే నమః.